स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अष्टमकक्षायाः कः रक्षति कः रक्षितः इति पाठस्य अभ्यासं सम्पादयन्तः स्मः। Welcome to online classes. In the class 8th, name of the lesson कः रक्षति कः रक्षितः. We are discussing the exercises of the lesson. Let us complete this today. अभ्यासः प्रथमः अभ्यासः प्रश्नानाम् उत्तराणि एकपदेन लिखत। अत्र पञ्चप्रश्नाः आसन्, पञ्चानामपि प्रश्नानाम् उत्तराणि सम्पादितानि। अनन्तरं प्रश्नद्वयं षट् प्रश्नाः, अत्र उत्तराणि सम्पादितानि। द्वितीयः अभ्यासः अस्ति पूर्णवाक्येन उत्तराणि लिखत। अत्र तु पूर्णवाक्येन उत्तराणि लेखनीयानि। एतत्तु पूर्वकक्षायां पाठस्य कस्मिन् भागे उत्तराणि सन्ति इति दर्शयित्वा अपि उत्तराणि उक्तानि। तृतीयः अभ्यासः रेखाङ्कितपदम् आधृत्य प्रश्ननिर्माणं कुरुताम्। अत्रापि उत्तराणि अस्माभिः सम्पादितानि, यथा विभक्ति अनुसारेण एवं अर्थानुसारेण। जागरूकतया कया, शाकफलानाम् आवरणैः कैः, वायुवेगः कः, अवकरकण्डोले कुत्र, वस्तूनि कानि, नदीतीरं कुत्र इत्यादि रूपेण प्रश्नानां निर्माणं कृतम्। सन्धिविच्छेदः पूर्वकक्षायां सम्पादितं। ग्रीष्म अधिकं ऋतौ ग्रीष्मर्तौ, बहिरागत्य बहिः अधिकम् आगत्य बहिरागत्य विसर्गसन्धिः, काञ्चित् काम् अधिकं चित् काञ्चित् अनुस्वारस्य स्थाने पञ्चमवर्णस्य आगमः भवति। तद्वनं तत् अधिकं वनं, तकारस्य स्थाने दकारस्य आगमः, वर्गस्य प्रथमवर्णस्य स्थाने तृतीयवर्णस्य आगमः, क च ट त प स्थाने ग ज ड द भ इति आगमनं व्यञ्जनसन्धिः भवति। कलमेत्यादीनां कलम अधिकम् इत्यादीनां कलमेत्यादीनाम् इत्यत्र गुणसन्धिः। अतीवानन्दप्रदोऽयम् अतीव अधिकम् आनन्दप्रदः अधिकम् अयम् अतीवानन्दप्रदोऽयम् इति अस्माभिः सन्धिच्छेदः सम्पादितः। विशेष्य विशेषणानां योजनं वयं जानीमः। विशेष्यं यस्मिन् लिङ्गे यस्मिन् वचने यस्यां विभक्तौ भवति, विशेषणम् अपि तस्मिन् लिङ्गे तस्मिन् वचने तस्यां विभक्तौ एव भवति। यथा काञ्चित् कां शान्तिं, स्वच्छानि गृहाणि, पिहिते सप्तमी अवकरकण्डोले, स्वच्छता स्त्रीलिङ्गे अस्ति, स्वच्छता स्वास्थ्यकरी इति। गच्छन्ति मित्राणि, अन्यत् अवकरं, महती क्षतिः, महती इति स्त्रीलिङ्गे, क्षतिः इति स्त्रीलिङ्गे, तत्र विशेषविशेषणरूपेण योजितानि। षष्ठः अभ्यासः वर्तते शुद्धकथनानां समक्षम् आम्, अशुद्धकथनानां समक्षं च न इति लिखत। If it is the statement is right, write आम्. If it is wrong, write no. प्रचण्डोष्मणा पीडिताः बालाः सायङ्काले एकैकं कृत्वा गृहाभ्यन्तरं गताः. So the people who are suffered from the hot summer, all the boys went into the home one by one. Is it? No. They came out of the home. Is it? No. मार्गे मित्राणि अवकरभण्डारं यत्र तत्र विकीर्णं दृष्ट्वा वार्तालापं कुर्वन्ति. Boys looking at the scattered wastage, speaking to each other. Yes, they are discussing about that.
अस्माभिः पर्यावरण स्वच्छतां प्रति प्रायः ध्यानं न दीयते. We don't give any concern for the cleanliness of our environment. Is it? We are we not giving? But the lesson they are not giving because everywhere it is scattered. But we are giving. Is it? वायुं विना क्षणमपि जीवितुं न शक्यते. Without oxygen we cannot live. Is it? रोसलिन् अवकरम् इतस्ततः प्रक्षेपणात् अवरोधयति बालकान्. Rosaline is stopping the boys to throw the dust here and there. Is it? No. Boys are stopping the Rosaline. Is it? Na. एकेन शुष्कवृक्षेण दह्यमानेन वनं सुपुत्रेण कुलमिव दह्यते. आम् आम् बालकाः धेनुं कदलीफलानि भोजयन्ति. Boys are feeding bananas to the cows. नदीजले निमज्जिताः बालाः प्रसन्नाः भवन्ति. The boys who are swimming, they are very happy. खलु? पुनरेकवारं पश्यामः. प्रचण्डोष्मणा पीडिताः बालाः सायङ्काले एकैकं कृत्वा गृहाभ्यन्तरं गताः न. मार्गे मित्राणि अवकरभण्डारं यत्र तत्र विकीर्णं दृष्ट्वा वार्तालापं कुर्वन्ति. अस्माभिः पर्यावरणस्वच्छतां प्रति प्रायः ध्यानं न दीयते. वायुं विना क्षणमपि जीवितुं न शक्यते. रोसलिन् अवकरम् इतस्ततः प्रक्षेपणात् अवरोधयति बालकान् न. एकेन शुष्कवृक्षेण दह्यमानेन वनं सुपुत्रेण कुलमिव दह्यते. बालकाः धेनुं कदलीफलानि भोजयन्ति. नदीजले निमज्जिताः बालाः प्रसन्नाः भवन्ति. अनन्तराभ्यासः अन्तिमाभ्यासः अस्ति. सो नौ घटनाक्रमानुसारं लिखतु. So please understand the lesson thoroughly according to the chronicle order. You have to rearrange these sentences. घटनां प्रथमं पाठस्य. पाठः सम्यक् अवगन्तव्यः. अनन्तरं क्रमरूपेण अत्र वाक्यानि योजनीयानि. उपरितः अवकरं क्षेप्तुम् उद्यतां रोसलिन् बालाः प्रबोधयन्ति. प्लास्टिकस्य विविधान् पक्षान् विचारयितुं पर्यावरणसंरक्षणेन पशून् इत्यादीन् रक्षितुं बालाः कृतनिश्चयाः भवन्ति. गृहे प्रचण्डोष्मणा पीडितानि मित्राणि एकैकं कृत्वा गृहात् बहिरागच्छन्ति. अन्ते बालाः जलविहारं कृत्वा प्रसीदन्ति. अनन्तरं शाकफलानाम् आवरणैः सह प्लास्टिक् स्यूतमपि खादन्तीं धेनुं बालकाः कदलीफलानि भोजयन्ति. वृक्षाणां निरन्तरं कर्तनेन ऊष्मावर्धनेन च दुःखिताः बालाः नदीतीरं गन्तुं प्रवृत्ताः भवन्ति. बालैः सह रोसलिन् अपि मार्गे विकीर्णमवकरं यथास्थानं प्रक्षिपति. मार्गे यत्र तत्र विकीर्णम् अवकरं दृष्ट्वा पर्यावरणविषये चिन्तिताः बालाः परस्परं विचारयन्ति. एवं वाक्यानि सन्ति. इदानीम् अहं वाक्यानाम् अर्थं वदामि. I am telling you the meanings of these sentences, so it will help you to understand the lesson better. उपरितः अवकरं क्षेप्तुम् उद्यतां रोसलिन् बालाः प्रबोधयन्ति. Boys educated the Rosaline who was throwing the dust from her first floor. प्लास्टिकस्य विविधान् पक्षान् विचारयितुं पर्यावरणसंरक्षणेन पशून् इत्यादीनां रक्षितुं बालाः कृतनिश्चयाः भवन्ति. To discuss the harm of plastic, to protect the animals, the boys are determined.
गृहे प्रचण्डोष्मणा पीडितानि मित्राणि एकैकं कृत्वा गृहात् बहिरागच्छन्ति. In the summer, boys are affected by the hot sun. They are one by one they are coming out. Ante balaha jalaviharam krutva prasidanti. In the end, so it is the last sentence. In the end, boys will take the dip into the river and feeling very happy. शाकाफलानाम् आवरणैः सह प्लास्टिक् स्यूतमपि खादन्तीं धेनुं बालकाः कदलीफलानि भोजयन्ति. Boys look at the cows eating along with the peels of fruits. The cows are eating plastic covers, so the boys feed them the fruits instead of the plastic covers. वृक्षाणां निरन्तरं कर्तनेन ऊष्मावर्धनेन च दुःखिताः बालाः नदीतीरं गन्तुं प्रवृत्ताः भवन्ति. The boys worried about the cutting of trees and the heat. They are very sad, so they want to go to the river. बालैः सह रोसलिन् अपि मार्गे विकीर्णम् अवकरं यथास्थानं प्रक्षिपति. Along with the boys, Rosalind also joins them and throws all the dust in the dustbin, all the garbage in the dustbin. मार्गे यत्र तत्र विकीर्णम् अवकरं दृष्ट्वा पर्यावरणविषये चिन्तिताः बालाः परस्परं विचारयन्ति. Boys look at the garbage thrown here and there on the way and they discuss about the pollution. Is it? प्रथमं वाक्यं गृहे प्रचण्डोष्मणा पीडितानि मित्राणि एकैकं कृत्वा गृहात् बहिरागच्छन्ति. They will come out of the house. Then they will see मार्गे यत्र तत्र विकीर्णम् अवकरं दृष्ट्वा पर्यावरणविषये चिन्तिताः बालाः परस्परं विचारयन्ति. Then they will start thinking. Then what will happen? Rosalind. उपरि अवकरं क्षेप्तुम् उद्यतां Rosalind बालाः प्रबोधयन्ति. Boys tell Rosalind not to throw. Then Rosalind also joined them. बालैः सह Rosalind अपि मार्गे विकीर्णम् अवकरं यथास्थानं प्रक्षिपति. Is it? Then शाकफलानाम् आवरणैः सह प्लास्टिक् स्यूतान् अपि खादन्तीं धेनुं बालकाः कदलीफलानि भोजयन्ति. कदलीफलानि भोजयन्ति. Then प्लास्टिकस्य विविधान् पक्षान् विचारयितुं पर्यावरणसंरक्षणेन पशून् इत्यादीनां रक्षितुं बालाः कृतनिश्चयाः भवन्ति. अनन्तरं किमस्ति? नदीं गन्तुम् इच्छन्ति. वृक्षाणां निरन्तरं कर्तनेन ऊष्मवर्धनेन च दुःखिताः बालाः नदीतीरं गन्तुम् इच्छन्ति खलु. अनन्तरम् अन्ते बालकाः जलविहारं कृत्वा प्रसीदन्ति. एवं भवन्तः क्रमेण लिखन्तु. एवं कः रक्षति कः रक्षितः इति पाठस्य सर्वेपि अभ्यासाः सम्पन्नाः वर्तन्ते. भवन्तः यथास्थानं लिखन्तु. भवतु शुभदिनं, भवतु अनुदिनं. धन्यवादाः.